अथ सकल सौभाग्यदायक श्री विष्णु सहस्रनाम स्तोत्रम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विनदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं सगते पौत्रमकल्मषम् सरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां मादिभूताय भोभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवां पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं गाप्येकं परायणम् स्तुवन्तः कं कमरचन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन् नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन् नमस्यश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्माधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् देवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगाक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि
तानि वक्ष्यामि विभूतये विष्णोर्नाम सहस्रस्य वेदव्यासो महान् ऋषिः छन्दो नष्टं तथा देवो भगवान् देवकी सुतः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिशामाहृदयं तस्य सन्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं भवविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भव भारतिबीजम् देवकी नन्दनस्रष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खवृन्नन्दकी चक्रेति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिशामासामगस्वामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे श्रीसहस्रनामपारायणे विनियोगः अथ ध्यानम् क्षीरोदन्मत्प्रदेशे शुचिमणिविलसत् सैकतैर्मौक्तिकानाम् स्मालाक्लिप्तासनस्थस्फटिकमणिनिभैः मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरतभ्रैरपरिविरचितैर्मुक्तपेयोषवर्षैः आनन्देन पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः गोत्पादौ यस्य नाभिर्मियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाशिरोद्योर्मुखमपि दानो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् सशङ्खचक्रं सकिरीटकुण्डलम् सवेदवस्त्रं सरसीरुहेक्षणां सहारवक्षस्थलशोभिगास्तुभां नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनपरे आसीनमम्बुधश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्त
मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणः कीर्तादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मनप्रभुः ध्रुवः अग्रह्यः शाश्वतः कृष्णो लोहिताक्ष प्रदर्शनः धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्व विश्वरेता प्रजाभवः संवत्सरो व्याधः प्रत्ययः सर्वदर्शनः अधः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिलमेयात्मा सर्वयोगविनिश्रितः वसर्वसमनः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिषा बभ्रुर्विश्वयोनिःशुचिस्रवाः अमृतः शाश्वतः सानुर्परारः महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रः चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांसो रमोघः सुचिरोर्जितः हरीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपो श्रीमानमेयात्मा महाधृधृत् महे श्वासो मयि भर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्धाता सन्धिवः स्थिरः अजो दुर्वर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्मे वातस्पतिरुदारधीः अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रवान् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः असंवर्तकोपन्नीरनिलो धरणीधरः स्वप्रसाद प्रसन्नात्मा विश्वभुग्विभः सद्गर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहे वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः दुर्धनो वाग्मी महेन्द्रो वसुतो वसुः अनेकरूप बृहद्रूपः शिबिभिश्च प्रकाशनः ओजस्तेजो युधिधरः प्रकाशात्मा प्रतापनः रिद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भारः सदविन्दुः सुरेश्वरः
औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतमभ्यभवन्नाथः पवनः पावनो नरः कामप्रदप्रभः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्राजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टा शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिरदेशानामप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो भरतो वायुवाहनः वासुदेवो बृहद्भानो नादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनकोलः सदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भः शरीरभृत् महर्धिरिद्धो वृद्धात्मा महर्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमितासनः तद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनोग्वः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धि परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदोत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रिदो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानः प्रमाणं बीजमव्ययम् अर्थो नक्तो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयोपो महामखः नक्षत्रनेमिर्नक्षत्रे यज्ञयुजो महेज्यश्च क्रतुस्तत्रं शतं गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुखौषः सुखदः सुरित् मनोहराजितः क्रोधो वीरबाहुर्विदारणः स्वापनस्वसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मे सतसाक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमकोमृतपः सोमः पुरुजित् पुरुषोत्तमः विनया जय सत्यसन्धो दासारः सात्वतां पतिः जीवो विनयदासाक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महदतिशयोऽन्तकः अजो महाराष्ट्रभाव्योजितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराह गोविन्दः सुषेण कनकाङ्गदी द्वय्या गभीरा गानो गुप्तश्चक्रगदाधरः मेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसप्तमः सुतन्वाखण्डपरशुरदारुणो द्रविडप्रदः दिविसृक्सर्वदृग्भ्यासो वाचस्पतिरयो निजः त्रिशामासामगः सामा निर्वाणं भेषजं विषक् सान्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् सुभङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभक्षो वृषप्रियः अनिवर्त्य निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सभक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः
सक्षस्वङ्गसदानन्दनन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्ण सर्वतश्चक्षुरनीशः शाश्वतस्थिरः रसोकाशोकनाशनः अर्चिस्मानर्चितः कुम्भ विशुद्धात्मा विशोधनः अनिरुद्ध प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्मा महातेजा महारगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सभ्यस्तभप्रियः स्तोत्रं सतिस्तोतारणप्रियः पूर्णं पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजमस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामनः भूता वासो वासुदेवः सर्वासु निलयो नलः धर्मः दर्पदो दृप्तो दुर्धरो धामराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्तिः सदाननः एकोनैकः सवक्कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गः चन्दनं विषमशून्यो कृताशीरचनश्चनः अमानीमानदो मान्यो लोकः स्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषधरा सर्वस्रविताम्बरः विग्रहो निग्रहो व्यग्रो नैकसिंहो गदाकृतः चतुर्मूर्तिः चतुर्बाहो चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः सुभङ्गो लोकसारङ्गः सुतन्तस्तन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दररत्ननाभः सुलोचनः अर्को वाचसनि शृङ्गे जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः नारदो महागर्तो महाभूतो महानिधिः अमृतांसोऽमृतवपः सर्वज्ञः सर्वतोमुखः शत्रुजित् शत्रुतापनः न्यग्रोधोदम्बरो स्वत्थश्चाणोरन्ध्रनिशोधनः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधोदम्बरो स्वत्थश्चाणोरन्ध्रनिशोधनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमर्तिरनघोचिन्त्यो भयकृद्भयनाशनः स्थूलगुणभृन्निर्गुणो महान् अधृता स्वधृता स्वास्य प्राग्वंसो वंशवर्धनः भारविद्गदितो योगी योगी स सर्वकामदः आश्रमाश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गङ्गोदमैकातमः अपराजितः सर्वसः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियारोहः प्रियकृत्प्रीतिवर्धनः व्यायसरतिर्ज्योतिस्वरतिर्हुतभुग्विभो रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकदोग्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्ति भुक् स्वस्ति दक्षिणः अरद्राकुण्डली चक्रे विक्रम्योर्जितशासनः शब्दाधिकः शब्दसः शिशिरः सर्वदीकरः अक्रोरपेशरो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतमयः पुण्यश्रवणकीर्तनः दोत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनं पर्यवस्थितः अनन्तरूपोऽनन्ताश्रयजितमन्युर्भयापहः चतुरस्वगभीरात्मा विदिशो व्यादिशो दिशः अनानिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिरङ्गतः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः पणवः पणः प्रमाणं प्राणनिलयं प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वः समिता प्रपितामहः यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञगद्यज्ञे यज्ञभक् यज्ञसाधनः
यज्ञान्तकृत्यज्ञगय्यामन्नमन्नादेव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकी नन्दनस्वच्छाक्षिदेशः पापनाशनः सङ्घवृन्नन्दगीचक्रेशाङ्गधन्वागदाधरः रसाङ्गपाणिरक्षोभ्यः सर्वप्राणायः सङ्घवृन्नन्दगीचक्रेशाङ्गधन्वागदाधरः रसाङ्गपाणिरक्षोभ्यः सर्वप्राणायः ते सर्वप्राणायः वनमाली गदेशांगी संगी चक्री चरंदगी श्रीमन्नारायण विष्णुर्वासुदेव विरक्षतो वनमाली गदेशांगी संगी चक्री चरंदगी श्रीमन्नारायण विष्णुर्वासुदेव विरक्षतो श्रीवासुदेव विरक्षतो नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं यैदं शृणुयात् नित्यं यस्ताभिः परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सौमत्रे हतमानवः वेदान्तको ब्रह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थे चाप्नुयात् धर्मम् अर्थार्थे चाप्नुयात् कामानवाप्नुयात् कामी प्रदार्थे चाप्नुयात् प्रजाः भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यदा प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेया प्राप्नोति क्वचिदाप्नोति दस्तु विन्दति भवत्यरोगदितिमान् पुनरोपगुणान्वितः रोगातो मुच्यते रोगाद्बद्धो मुच्येतबन्धनात् भयान्वच्चेत भेदस्थो मुच्येतापन्नापदः दुर्गाण्यतितरत्याशो पुरुषः पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनाम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः यजेतात्मसुखाक्षान्ते श्रीधृते स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न समामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे जौसचन्द्रार्कनक्षत्रं खं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि सुन्दरवंशयक्षोरगराक्षसं जगत्पसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहो क्षत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पितः आचार प्रथमो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्यैश्चेत् पुरुषः श्रेया प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं वदन्ति ये पुष्कराक्षं विश्वेश्वरमजं देवं जगतः प्रभवाप्यं वदन्ति ये पुष्कराक्षं नदे यान्ति पराभवं नदे यान्ति पराभवं नमः इति श्री अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सुत एव न संशयः नमः इति श्रीव्यास उवाच वासुनात् वासुदेवस्य वासितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमस्तुते नमः इति श्रीपार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो श्रीश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वराननां नमः इति ब्रह्मोवाच नमस्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षितिरोर्बाहवे सहस्रनाम्ने पुरुषाय सहस्रते सहस्रकोटिगधारिणे नमः श्रीसहस्रकोटिगधारिणे नमः इति संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः
तथा श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मामे जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय चतुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताभिषण्णासितिराश्चभीताः घोरेषु तप्यादिषु वर्तमानाः सङ्केतनारायण सप्तमात्रां विमुक्तदुःखासुखिनो भवन्तु यदा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवा दासोऽहं तव केशव विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम ॐ सर्वं श्रीकृष्णार्पणमस्तु।